श्री गुरुभ्यो नमः। इदानीं श्रीमद् विद्या श्रीश तीर्थानां अशीति वर्ष वर्धन्त्युत्सवः प्रचलति इति महतः आनंदस्य विषयः। एतेषां स्वामीपादानां पूर्वाश्रमे परिचयः मया प्राप्तः अस्ति। पूर्वाश्रमे एते प्रोफेसर डी प्रह्लादाचार्याः आसन्। एतेषां प्रप्रथमं परिचयः मया दर्भंगा नगरे प्राप्तः। अहं चिन्तयामि 1998 वर्षम् इति। तस्मिन् वर्षे दर्भंगा मध्ये कामेश्वर सिंह संस्कृत विश्वविद्यालयः अस्ति। तस्मिन् विश्वविद्यालये एकं वर्कशॉप आयोजितमासी। तत्र गोकुलनाथोपाध्यायानां दिक्कालनिरूपणम् इति एकः स्वल्पः ग्रन्थः। तस्य ग्रन्थस्य पाठनमेव तस्यां कार्यशालायां निश्चितम् आसीत्। दर्भंगाप्रदेशीयाः एवं काश्यां स्थिताः अनेके विद्वांसः तत्र अध्यापकत्वेन आगताः। एकविंशतिदिनपर्यन्ता सा कार्यशाला आसीत्, परन्तु पुस्तकस्य आकारः एकविंशतिपृष्ठात्मकः एव। ग्रन्थस्तु समीचीनः आसीत्। तत्र अध्यापकत्वेन केषुचित् दिवसेषु आचार्याः डी प्रह्लादाचार्याः अपि आसन्। तदानीमेव तेषां प्रथमं दर्शनं मया लब्धम्। अहं तु तत्र श्रोतृगणे उपविष्टः आसम्। तदा मदीयां व्युत्पत्तिं ते अवगत्य मां पृथक् बहिः आगमनावसरे आहूय मम परिचयं प्राप्तवन्तः। तथा तैरेव अहं पाजकक्षेत्रे श्रीमत् विद्या तीर्थ श्रीचरणानां आध्यक्ष्ये या द्वैताद्वैतसभा सम्पन्ना तत्र अहम् आहूतः। अहं काश्याम् आसं तदानीं। काशीतः तत्र प्रप्रथमं तत्र पाजकक्षेत्रं गतवान्। उडुपीं गत्वा ततः ते पाजकक्षेत्रं नीतवन्तः मां। तत्र अहं चिन्तयामि आरम्भणाधिकरणे विचारः जातः। मध्ये प्रसङ्गवशात् अद्वैसिद्धौ ब्रह्मानन्दीयेपि अनेके विचाराः आगताः। तत्र एन् एस् रामानुजताताचार्याः अपि आगताः आसन्। एतादृश सभासु मम प्रथमः प्रवेशः तदानीम् आसीत्। ततः प्राक् अहं शृङ्गगिरिसभायां वाक्यार्थम् उक्तवान् अस्मि। एवम् अन्यत्रापि बहुत्र सभासु वाक्यार्थम् उक्तवान् अस्मि, परन्तु द्वैताद्वैतचर्चायाः सः मम प्रथमः अवसरः आसीत्। ततः परं श्रीचरणाः अतीवसन्तुष्टाः, मां पुनः अपि आहूतवन्तः। मया काश्यां किञ्चित् कार्यं क्रियमाणमासीत्। अस्मद्गुरुचरणैः क्रियमाणं ग्रन्थप्रकाशनं, महेश अनुसन्धानसंस्थानस्य ग्रन्थशोधनादिकार्यं मया क्रियमाणमासीत्। कदा श्रीमद्भिः प्रह्लादाचार्यैः श्रीमद्विद्यामान्यतीर्थानाम् आदेशेन मम कृते एकं स्वहस्तेन लिखितं पत्रं प्रेषितमस्ति, यस्मिन् पत्रे तैः इदमुक्तं यत् प्रायः पञ्चदशदिवसपर्यन्तं बेङ्गलूरुनगरे आगत्य द्वैताद्वैतचर्चा क्रियते चेत् महान् लाभः भवेत् इति श्रीचरणाः अभिप्रयन्ति। सर्वा व्यवस्था अस्माभिः क्रियते इत्यादि इत्यादि। परन्तु मम अवकाशः न लब्धः, तस्मिन् समये न गतः इति अन्यत्। परन्तु ततः परं
अनेकासु द्वैताद्वैत चर्चासु अहम तत्र तत्र भागं गृहीतवान् अस्मि। मम महान् प्रमोदः वर्तते। आचार्याणां यदा तिरुपति विद्यापीठे कुलपतित्वेन नियोजनं जातं तदा तेषां इतोपि घनिष्ठः सम्बन्धः मया प्राप्तः। तत्र शास्त्रार्थ प्रशिक्षणवर्गः इति कश्चन वर्गः तैः आरब्धः। प्रायः विंशतिदिनपर्यन्तं वा एकविंशतिदिनपर्यन्तं वा सः वर्गः प्राचलत्। तत्र अहं काशीतः आगतः, कानिचित् दिनानि स्थित्वा पाठितवान्। पुनश्च शास्त्रवारिधिः इति एकः कार्यक्रमः, शास्त्रवर्धनार्थं शास्त्रपाठनकार्यक्रमः अपि तैः प्रचालितः। आचार्याः वस्तुगत्या स्वभावतः अतीव मृदवः इति अहं चिन्तयामि। कदापि तेषां मुखे क्रोधः मया न दृष्टः। अत्यन्तं सात्विकभाषया एव वादविवादावसरेपि ते स्वपक्षम् उपस्थापयन्ति स्म। वस्तुतः ममापि कदाचित् विचारावसरे किञ्चिदिव ध्वनेः वर्धनं स्यात्। नाम कस्मिंश्चित् अंशे ममापि कश्चन रजोगुणांशः उद्भूतः भवितुमर्हति, परन्तु आचार्याणां सात्विकगुणं दृष्ट्वा मया इदं शिक्षणीयम् इति मया अवगतम्। अथ च तैस्सह मम प्रप्रथमं काश्यां एकस्मिन् लौकिक किमुच्यते सेमिनार् मध्ये गमनम् आसीत्। तैस्सह मया गतं तत् वस्तुगत्या मम विमानप्रयाणस्य प्रथमः अवसरः। अहं तावत्पर्यन्तं विमानस्य नाम श्रुतवान् अस्मि, उपरि आकाशे उड्डयनं दृष्टवान् अस्मि, परन्तु गमनस्य मम अवसरः नासीत्। विमानपत्तने गत्वा किं कर्तव्यमित्यपि मया न ज्ञातमासीत्। तदा एतैरेव मम बोधनं कृतं, किं कर्तव्यम् इत्यादिकं बहु साहाय्यम् अनुष्ठितम् इति अहम् इदानीमपि स्मरामि। ततः परं तेषां बहुत्र शास्त्रार्थविचारे अथ च अनेकदा तैः अस्माकं विद्यालये एव आगत्य सदस्तु भागः गृहीतः अस्ति, सदः अपि स्वयमेव अत्र प्रवर्तितमस्ति। अत्र अनेकेषु सन्दर्भेषु तेषाम् अनुग्रहः अस्माभिः प्राप्तः अस्ति। वस्तुगत्या एतादृशानां महनीयानां वर्धन्त्युत्सवः अस्माकं सर्वेषाम् अपि आनन्ददायकः इत्यत्र लेशतः अपि सन्देहो नास्ति। अहं तेषां श्रीचरणानां पादकमलयोः साष्टाङ्गप्रणामान् समर्पयन् एतावतैव मदीयं भाषणमिदम् उपसंहरामि।